सौन्दर्य लि स्लोकं रागं सेरु कलादी नमो नमो सरस्वत्या लक्ष्म्या सरस्वत्या लक्ष्म्या विधिपत्नो विहरते विधिरिसपत्नो विहरते रते रतेः पातिव्रत्यं चिथिलयधिरं ये नवपुषा चिथिलयधिरं ये नवपुषा चिरं जीवन् नेहक्षभित चिरं जीवन् ने एव क्षवित पशुपाः सव्यतिहरघ पशुपाः सव्यतिहरघ परानन्दाभिह्यम् परानन्दाभिह्यं नन्दाभिष्यं रसयधिरसं ध्वद्भजनवान् रसयधिरसं त्वद्भजन वान् सरस्वत्या लक्ष्म्या विधिगरिसपत्नो विगरते सरस्वत्या लक्ष्म्या विधिगरिसपत्नो विगरते रतेखे पातिवृत्यम् शिथिलयदिरं ये नवपुषा प्रत्येघे पातिवृत्यं शिथिलयदिरं ये नवपुषा चिरं जीवन्नि वक्षभित वसुभाः सव्यतिखरघिरं जीवन् एव छितः पशुभाः सव्यतिखरघः परानन्दाभिह्यम् रसयदि रसं द्वद्भजनवान् परानन्दा बीह्यं रसयदि रसं द्वद्भजनवान् सरस्वत्याः लक्ष्म्याः विधिगरिसपत्नो विह्रते रतेघेः पातिवृत्यं चिथिलयदि रं नवपुषा सरस्वत्याः लक्ष्म्याः विधिगरिसपत्नो विघरते रतेखे शिथिलयधिरं ये हि नवपुषा चिरं जीवन्नेव शभितपसुपाः सौयतिहरघ परानन्दा बिह्यं रसयदि रसं तद्भजनवान् चिरं जीवन्नेव शभितपशुपाः सव्यतिहरघ परानन्दा बिह्यं रसयधिरसंध्वद्भजनवान् सरस्वत्याः लक्ष्म्या विधिगरिसपत्नो विहरते रतेः पाथिव्रत्यं चिथिलयतिरं ये हि नवपुषा चिरं जीवन्नेव क्षपिथ वसुपाः सव्यतिहरख परानन्दा बीह्यं रसं ध्वजनवान् सरस्वत्या लक्ष्म्या विधिगरिसभत्नो विहरते रतेघे ോകത്തൊരു തായേ ഉവൻ ബ്രഹ്മാവും വിഷ്ണുവും കൂടാമപടക്കൂടിയ അളവിൽ நிறைந்த ஞானத்துடனும் செல்வத்துடனும் எல்லையில்லாத இன்பத்தை அடைகின்றான் மன்மதனைப் போன்ற மேனி எழிலைப் பெற்று ரதி தேவியின் பதிவிரத்தை தன்மையையும் கலங்கச் செய்கிறான் சம்சார பந்தம் என்னும் இகவாழ்வின் கட்டுக்களையெல்லாம் நீக்கியவனாக பிரச்சித்தமான பேரானந்தம் பிரசித்தமான பேரானந்தம் என்னும் இன்பரசத்தை பெற்று സിഞ്ജീവിയാഴ്ച ഓം ശ്രീമാത്രേ നമക